येनाक्षरसमां न्यायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तीश्वरि च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। विप्रत्यय प्रकरणे प्रत्ययस्थात् कात् पूर्वस्य आत इदाप्यसुपः इति सूत्रं प्रचलति। तत्र वयं किञ्चित् अग्रे गतवन्तः। प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारः स्यात् आपि परे सः आप सुपः परो न चेत्। तदनुसारं वयं सर्विका कारिका इति रूपद्वयमपि निष्पादितवन्तः। तदनन्तरं तत्र दलप्रयोजनविषये प्रतिपादनम् आरब्धम्। तत्र प्रथमं पदं तत्र दलप्रयोजनम् अतः इति किमर्थम् इति उक्तम्। अकारस्य तत्र अकारात् इति तत्र अकारविषये तत्र चर्चा जाता। तस्य तत्र वयं विवरणं कृतवन्तः। अतः इति तत्र किमर्थम् इति पृष्टः। तस्य उत्तरमुक्तं तत्र किं नौका इति तत्र एकं प्रत्युदाहरणं तत्र दर्शितम्। तत्र अकारस्य ग्रहणम् अकारस्य इकारः भवति इति किमर्थम् इति प्रश्नः आसीत्। नौका इति प्रत्युदाहरणं तत्र दर्शितम्। तदनन्तरं प्रत्ययस्थात् इति किमर्थम् इति विषयः चर्चितः। तस्य उत्तरमुक्तं प्रत्यये वर्तमानात् तकारात् पूर्वस्य अकारस्यैव इकारादेशः भवति न तु प्रकृतिस्थात् इति उक्तम्। प्रकृति वा भवतु धातो वा भवतु तत्र प्रत्ययस्थात् ककारात् पूर्वस्य भवति प्रकृति न भवति। तद्दर्शयितुम् एकं प्रत्युदाहरणं दर्शितं। तत्र शक्नोति इति शका इति तत्र यः ककारः दृश्यते सः ककारः प्रत्ययस्थः नास्ति। प्रत्ययस्थः नास्ति इति कृत्वा तत्र तस्मात् ककारात् पूर्वस्य अकारस्य किं न भवति इकारादेशः न भवति इत्यपि अस्माभिः ह्यः चर्चितम्। तत्र सूत्रार्थे असुपः इति शब्दः अस्ति। असुपः इत्यस्य आशयः अहं ह्यः एव उक्तवान्। सः प्रसज्यप्रतिषेधः सुपः परो न चेत् सः आप्। तत्र नियमः अस्ति ककारात् पूर्वस्य अकारस्य इकारादेशः भवति तन्निमित्तं तस्य निमित्तमस्ति आप् परे आपि। तत्र सः आप् सुपः परो नो चेत् इति असुपः इति शब्दः तत्र दत्तः। तत्र तस्य लाभः तस्य प्रयोजनं किम् इति विषयः। अर्थात् तत्र टाप् सुपः परे न स्यात्। यदि टाप् सुपः परे अस्ति चेत् तत्र किं न भवेत् तत्र ककारात् पूर्वस्य अकारस्य इकारः न स्यात्। तर्हि तत् किमर्थम् अयं प्रयोगः अत्र तेन कः लाभः तस्य प्रयोजनं किम् इति चर्च्यते अग्रे असुपः किम् इति।
ततः अद्य अस्माभिः द्रष्टव्यमस्ति असुपः किम् इति अस्ति। तस्य कृते प्रत्युदाहरणं दत्तमस्ति बहुपरिव्राजका नगरी इति उदाहरणं प्रत्युदाहरणमस्ति। बहु तत्र किमस्ति बहुपरिव्राजका नगरी। यदा एवमस्ति गृहादिकं सर्वं परित्यज्य वनादिकं ये व्रजन्ति अथवा ये गच्छन्ति ते परिव्राजकः। परिपूर्वक व्रजधातु व्रजधातोः नुल् प्रत्ययः नुल् प्रत्ययस्य अक आदेशे तत्र उपधावृद्धिरपि भूत्वा परिव्राजकः इति शब्दः भवति। परिव्राजकः इति शब्दः भवति। एतस्य प्रक्रिया दर्शनीया वा अथवा भवन्तः अहं वदामि चेत् चलति वा? समयः अन्यथा बहु गच्छति। किं भवति? बहुपरिव्राजक परिव्राजक इति शब्दः किं भवति? केवलम् एकवारं दर्शयामि शब्दः। परि अनन्तरं किमस्ति? व्रज व्रज तदनन्तरं किं भवति? नुल् नुल् इत्यस्य वु इत्येव अहं लिखामि। वु इत्यस्य किं भवति? अक आदेशः। राइट? तर्हि तत्र वृद्धि भवति। तर्हि परिव्राजक अहम् एतावत् किमर्थं कृतवान् इत्युक्ते क्षम्यताम्, तत्र कथं तस्य रूप शब्दस्य तत्र कप्रत्ययः अस्ति। कप्रत्ययः अस्ति। परिव्राजक इति शब्दः भवति। बहवः परिव्राजकाः यस्यां नगर्याम् इति विग्रहवाक्यं। पुनः किमस्ति? बहवः परिव्राजकाः यस्यां नगर्याम् इत्यर्थे बहुपरिव्राजक शब्दः तत्र बहुव्रीहि समासः। पश्यतु, तत्र प्रातिपदिकं भवति। तत्र वस्तुतः बहवः इति तस्य किं भवति? बहुपरिव्राजका नगरी इति अस्ति खलु। बहु अस्ति, जस अस्ति, परिव्राजक इति अस्ति, जस पुनः इति अस्ति। तर्हि तत्र किं भवति? एतस्य समासः भूत्वा कः शब्दः भवति? बहुपरिव्राजक इति शब्दः निष्पद्यते। बहुपरिव्राजक इति शब्दः निष्पन्नः। राइट? एतावत्पर्यन्तं स्पष्टम् अभवत्। नगरी इति विशेषणमस्ति। नगरी इति विशेष्यं। नगरी विशेष्यम् अस्ति इति कृत्वा तत्र किं भवति? कः प्रत्ययः भवति? अकारान्तशब्दः टाप् प्रत्ययः भवति। राइट? स्त्रीत्व विवक्षायां टाप् प्रत्ययः अभवत्। तर्हि किं भवति? कः शब्दः भवति इदानीं? बहु परिव्राजका इति शब्दः निष्पन्नः। राइट? अत्र पश्यतु, आप अस्ति, परन्तु आपः पूर्वं सुप् अस्ति। लुप्तः अस्ति सुप्, परन्तु सुप् अस्ति तत्र। कथं? बहु जस् परिव्राजक जस्, जस् इति सुप् अस्ति। तर्हि अत्र यः टाप् प्रत्ययः अस्ति सः टाप् प्रत्ययः सुपः परे अस्ति। सुपः परे टाप् प्रत्ययः अस्ति इति कृत्वा अत्र किं न स्यात्?
अत्र ककारात् पूर्वस्य अकारस्य इकारादेशः न भवति। अन्यथा बहुपरिव्राजिका इति भवति स्म। परिव्राजका इति भवति, परिव्राजिका इति भवति, परन्तु बहुपरिव्राजिका इति न भवति। किमर्थम् इत्युक्ते तत्रत्य ककारः तत्र किमस्ति, तत्रत्य टाप् प्रत्ययः आप् अस्ति, सः कीदृशः अस्ति, सः सुपः परे अस्ति। तर्हि सुपः परे यत्र टाप् भवति तत्र किं न स्यात्, तत्र ककारात् पूर्वस्य अकारस्य इकारादेशः न स्यात्। तदर्थं सूत्रे असुपः इति शब्दः प्रयुक्तः इति तस्य विवरणम्। इदानीं भवद्भिः तत् ज्ञातं स्यात्, बहुपरिव्राजका इति तत्र तत्र एवं नियमः अस्ति, तत्र तत्र एवम् अस्ति असुपः इति। तत्र एतदपि अहम् उक्तवान्, असुपः इति न सुपि परे इति प्रसज्यप्रतिषेधः अस्ति, पर्युदासः नास्ति। पर्युदासः भवति चेत् तत्र सुभिन्न अथवा सुबन्ध तदादिभिन्न इत्यादि शब्दाः तत्र तदार्थः भवति। तद् एकविषयः अस्ति एवं, तदा अग्रे कालान्तरे भवन्तः चर्चां कुर्युः। इदानीं मास्तु, इदानीं वयं तावदेव उक्त्वा तत्र केवलं प्रसज्यप्रतिषेधः नञ् इति अस्माभिः ज्ञातव्यम्। तत्र पुनः इदानीं सः विषयः चर्चितः, इत्युक्ते बहुपरिव्राजका नगरी इति अस्ति। तर्हि असुपः इत्यस्य प्रत्युदाहरणं तद्दत्तम्। तत्र पुनः अग्रिमः प्रश्नः, ककारात् पूर्वस्य इति किमर्थम्, ककारात् पूर्वस्य अकारस्य इति किमर्थम्, कात् किम्, कात् किम् इति प्रश्नः। तस्य उत्तरं प्रत्युदाहरणरूपेण तत्र दत्तमस्ति, नन्दना इति उदाहरणं। नन्दना भवन्तः जानन्ति, ये बहवः मम कृदन्तप्रकरणवर्गे आसन् इति कृत्वा तस्य प्रक्रियामपि भवन्तः जानन्ति। तत्र कथं भवति, नन्दना इति नन्दयति, नन्दयति इति नन्दनः। भवन्तः जानन्ति, नन्दिग्रहि पचादिभ्यो लुणिन्यचः, ल्यु ल्यु प्रत्ययः, नन्दधातु, नन्दधातोः किं भवति, नन्दधातोः अन् ल्यु ल्यु भवति। ल्यु, तस्य ल्यु इति अहं ल्यु न लिखामि, यु लिखामि, यु लिखामि। यु इत्यस्य कः आदेशः भवति, अन आदेशः भवति। एकक्षणम् इति भवति। तत्र अन इति आदेशः भवति। तर्हि किं भवति, नन्दन इति शब्दः भवति। नन्दन इति शब्दः भवति। तस्मात् टाक् प्रत्ययः, तत्र कः शब्दः, तस्य स्त्रीलिङ्गे नन्दन इति शब्दस्य स्त्रीलिङ्गे नन्दना इति अस्ति। एषा प्रक्रिया अस्ति। तत्र नन्दना इत्यत्र पश्यतु, नन्दना इत्यत्र किमस्ति, अन्य सर्वलक्षणानि तत्र सन्ति, परन्तु ककारात् पूर्व अकारः नास्ति। यदि सूत्रे ककारात् पूर्व इति न वदति तर्हि किं भवति स्म, नकारात् पूर्वस्य अकारस्य अपि इकारादेशः भवितुम् अर्हति स्म तत्र। तर्हि तत् मास्तु, तत्र ककारात् पूर्वस्य अकारस्यैव इकारादेशः भवेत्। अन्येषां वर्णानां पूर्वं ये वर्णाः, अन्येषां वर्णानां तत्र पूर्वं यः अकारः भवति तेषां तु किं न भवेत् इति, तेषां वर्णानां तत्र तस्य अकारस्य इकारादेशः न भवति इति। अर्थात् ककारात् पूर्वस्य अकारस्य एव इकारादेशः स्यात्, अन्येषां वर्णानां पूर्वस्य अकारस्य इकारः न स्यात् इति। तदर्थं तत्र कात् इति, अत्र ककारः नास्ति, अत्र नकारः अस्ति। तेन कारणेन अत्र नकारात् पूर्वस्य अकारस्य इकारादेशः नास्ति। एतादृशानि अन्यानि प्रत्युदाहरणानि द्रष्टव्यानि।
तावदेव तस्मिन् विषये इति ककारात् इत्यस्य प्रयोजनं कात् इत्यस्य प्रयोजनं प्रतिपादितम् तत्र पश्यतु कात् इति किं पूर्व नन्दना इति अस्ति इदानीं कात् पूर्वस्य इति किमर्थम् इति अस्ति तत्र निश्चयः तत्र अस्ति तत्र किं भवितुमर्हति अहं सामान्यरूपेण वदामि तत्र पूर्वस्य इति प्रयोगः यदि न भवति तर्हि तस्मादित्युत्तरस्य इति पञ्चमी अस्ति खलु तत्र प्रत्ययस्थात् कात् पूर्वस्य इति पञ्चमी अस्ति पञ्चमी अस्ति चेत् तत्र परिभाषा प्रवर्तते का परिभाषासूत्रमस्ति तस्मादित्युत्तरस्य इति तस्मादित्युत्तरस्य इति परिभाषाम् आश्रित्य तत्र किं भवति पूर्वस्य इति प्रयोगः यदि न क्रियते तर्हि परस्यापि भवितुमर्हति तस्मादित्युत्तरस्य इति परस्यापि भवितुमर्हति परस्य इत्युक्ते ककारात् परस्य अकारस्यापि तत्र किं भवितुमर्हति तत्र प्रत्ययस्तात् कात् पूर्वस्य इति प्रत्ययस्तात् कात् परस्यापि अकारस्य तत्र एतद् भवितुमर्हति इति कृत्वा तत्र किं भवति अव्यवहित उत्तरवर्ती अकारस्यापि तत्र किं भवितुमर्हति इकारादेशः भवितुमर्हति तद् मा भवतु परस्य मा भवतु पूर्वस्य एव अकारस्य इकारादेशः भवेत् इति तत्र तदर्थम् एकं प्रत्युदाहरणं दर्शितमस्ति तत्र किमस्ति कटुका इति शब्दः अस्ति कटुका इति शब्दः तत्र प्रत्ययस्थककारः कटुक इति अस्ति तत्र पश्यतु कटुशब्दात् अत्र पश्यतु कटुशब्दात् कप् प्रत्ययः टाप् सवर्णदीर्घः इति स्वार्थे कप् प्रत्ययः कटुशब्दात् स्वार्थे कप् प्रत्ययः भवति कप् प्रत्ययः भवति चेत् किं भवति कटु इति भवति अनन्तरं कप् प्रत्ययः कटुक अनन्तरं टाप् पश्यतु एवं कटुका इति भवति अत्र पश्यतु यदि वयम् एवं कुर्मः यदि सूत्रे पूर्वस्य इति शब्दः नास्ति तर्हि किं भवितुमर्हति स्म परस्य अकारस्य भवितुमर्हति स्म ककारात् पूर्व अकारः नास्ति अत्र उकारः अस्ति मास्तु चिन्ता नास्ति परन्तु सूत्रे यदि वयं वदामः सूत्रे यदि पूर्वस्य इति पदस्य प्रयोगः यदि न क्रियते ककार उत्तरस्य अकारस्य तत्र भवितुमर्हति स्म कारणम् अन्यलक्षणानि सर्वाणि सन्ति ककारः अस्ति सः प्रत्ययस्थः अस्ति आप् अस्ति परे सः असुपः अपि तदपि अस्ति सर्वलक्षणानि तत्र भवन्ति तर्हि तत्र ककारात् पूर्वस्य इति प्रयोगेण तस्मादित्युत्तरस्य इति परिभाषाम् आश्रित्य ककारात् उत्तरस्य अकारस्य किं न भवेत् इकारादेशः न भवेत् तदर्थं सूत्रे पूर्वस्य इति पदस्य तत्र प्रयोगः कृतः अग्रिमः प्रश्नः तत्र अतः इति तपरकरणं किमर्थम् अतः इति तपरकरणं किमर्थम् कुत्र अतः इति तत्र प्रत्ययस्थात् कात् पूर्वस्य इति अस्ति खलु प्रत्ययस्थात् कात् पूर्वस्य अतः इत् स्यात् इति अतः इत् स्यात् इति ह्रस्व तपरकरणं तपरस्तत्कालस्य भवन्तः जानन्ति तपरकरणेन कः लाभः तपरः तत्कालस्य तत्र अतः इति तपरकरणं कृतमस्ति तपरकरणस्य कः लाभः तत्र उक्तम् अकारस्य तपरकरणेन स्पष्टम् उत्तरमस्ति तत्र मम बहु विवरणस्य आवश्यकता नास्ति भवन्तः जानन्ति तथापि तपरः इति तत्र ह्रस्वस्य अकारस्यैव इकारः आदेशः भवेत् अन्येषाम् अकार दीर्घ वा प्लुत अकाराणाम् अकारयोः तत्र किं न भवेत्
तत्र इकारादेशः न भवेत्। तदर्थं तपरः, तपरकरणेन ह्रस्वाकारः इति तपरस्तत्कालस्य। तस्यापि एकं प्रत्युदाहरणं दत्तमस्ति। तत्र किमस्ति? राका इति प्रत्युदाहरणमस्ति। राका इति शब्दः, राका इत्युक्ते पूर्णिमा रात्रि इत्यर्थः। पूर्णिमा दिवसस्य रात्रि भवति खलु, तस्य राका इत्युच्यते। राका इति भवति। राति, रादाने इति धातुः अस्ति। रादाने इति प्रकाशं ददाति इत्यर्थे, प्रकाशं ददाति इत्यर्थे राधातोः तत्र उणादि कप्रत्ययः, उणादि कप्रत्ययः तत्र उणादि कृदाधारार्चिकलिभ्यः कः इति सूत्रमस्ति। कृदाधारार्चिकलिभ्यः कलिभ्यः कः इति उणादिसूत्रं पश्यन्तु भवन्तः। तत्र अस्ति, तेन सूत्रेण कप्रत्ययः भवति। कप्रत्ययः भवति चेत् तत्र किं भवति? रा इति धातुः कप्रत्ययः, ततः ताप् एवं भवति, एवं भवति। तर्हि अत्र पश्यतु किं भवति? रा कप्रत्ययः, तदनन्तरं टाप्, तर्हि किं भवति? राका इति रूपं भवति। किं रूपं भवति? राका इति प्रातिपदिकं भवति। राका इति प्रातिपदिकं भवति। रा धातोः निष्पन्नः शब्दः। अत्र पश्यतु, यदि ह्रस्वस्य अकारस्य इति सूत्रे प्रयोगः नास्ति तर्हि किं भवति स्म? दीर्घस्य अकारस्यापि इकारः भवितुमर्हति स्म, अनन्तरं प्लुतस्यापि भवितुमर्हति स्म। अत्र पश्यतु, ककारात् पूर्वं दीर्घ आकारः, दीर्घः अकारः, तत्र तपरकरणेन दीर्घस्य अकारस्य इकारादेशः न भवेत्, न स्यात्। तदनिष्टमस्ति, तस्य इष्टता नास्ति इति कृत्वा सूत्रे किमस्ति? अतः इति तपरकरणं कृतमस्ति। तेन राका इति प्रत्युदाहरणम्। अत्र ककारात् पूर्वं दीर्घः अकारः, दीर्घः अकारः अस्ति इति कृत्वा तत्र इकारादेशः न भवति। तत्र तु राका इत्येव रूपं भवति। पुनः इतोपि एकं बहुदल, अत्र प्रत्येकं पदस्य तत्र विवरणमस्ति, तेन किञ्चित् दीर्घं गच्छति एतत् विषयम्। आपि, आप् परे इति किमर्थम् इति प्रश्नः, अन्तिमः प्रश्नः। आप् परे इति, आप् प्रत्यये परे इति किमर्थम् इति, तस्य प्रत्युदाहरणं दत्तमस्ति। कारकः इति शब्दः। कारकः, कारकः वयं ह्यः अपि दृष्टवन्तः। कारिका इति कृञ्धातु, कृञ्धातोः ण्वल् प्रत्ययः, ण्वल् प्रत्ययस्य अक आदेशः, तर्हि कारक इति शब्दः भवति, निष्पन्नः भवति। किं भवति? कृ अनन्तरं ण्वल्, तस्य अक आदिवृद्धि, तर्हि किं रूपं? का इति कारक इति प्रातिपदिकं, कारक इति प्रातिपदिकं भवति। अत्र कारक इत्येव अस्ति, कारकः, तस्मात् सुप्रत्यये रुत्वे विसर्गे कारकः इति रूपं, करोति इति कारकः। अत्र पश्यतु, अत्र टाप् नास्ति, अत्र सुप्रत्ययः रुत्वे विसर्गे कारकः इति शब्दः। अत्र टाप् नास्ति परे, टाप् परे नास्ति इति कृत्वा अत्र ककारात् पूर्व अकारस्य इकारादेशः नास्ति, अन्यथा तत्र कारिकः इति रूपं भवति स्म। तर्हि एतदर्थम्, अर्थात् यत्र आप् परे नास्ति, आप् परे नास्ति तादृशस्थानेषु ककारात् पूर्वस्य अकारस्य इकारादेशः न स्यात्। तदर्थं सूत्रे कः शब्दः दत्तः? तत्र आपः इति शब्दः दत्तः।
आपः न आपि किमस्ति आपु प्रत्यये परे इति अस्ति खलु प्रत्ययस्थात् कात् पूर्वस्य इताप्य शुभः आपि इति दत्तमस्ति इति एतावत् एतस्य सूत्रस्य विवरणमस्ति किञ्चित् दीर्घं सूत्रमस्ति तत्र वार्तिकानि अपि बहूनि वार्तिकानि बहूनि न द्वित्रिवार्तिकानि सन्ति इति मन्ये पश्यामः तत्र वयम् अग्रे गच्छामः इदानीं तो मामक नरकयोर उपसंख्यानम् इति तत्र वार्तिका मामक नरकयोर उपसंख्यानम् इति अस्ति तत्र शब्दद्वयस्य कात् पूर्वस्य अतः इत्यस्य इति सर्वं तत्र अर्थः भवति किमस्ति कात् पूर्वस्य अतः इत्वस्य उपसंख्यानं कर्तव्यम् इति वार्तिकस्य पूर्णस्वरूपं किमस्ति मामक नरकयोः मामकशब्दस्य नरकशब्दस्य च किं कात् पूर्वस्य अतः अकारस्य इत्वस्य उपसंख्यानं कर्तव्यम् तत्रापि अककारात् पूर्वस्य अकारस्य इत्वं भवति इति तत्र विशेषनियमः क्रियते तत्र मामक नरक शब्दयोः कात् पूर्वस्य इत्वं वक्तव्यम् इत्यर्थः इति तत्र दत्तमस्ति भवतां बालमनोरमायां तत्र वार्तिकस्य अर्थः दत्तः मया प्रतिपादितः च तत्र पश्यतु तत्र विषयः अस्ति अयं विषयः अग्रे भवति कृतन्तप्रकरणे उत्तरकृतन्तप्रकरणे एतस्मिन् विषये पुनः चर्चा भवति तत्र अहम् एतस्मिन् विषये अधिकं विवरणं करिष्यामि इदानीं किञ्चित् उपरि गच्छामि तत्र मम इयम् इत्यर्थे युष्मदस्मदोर् अन्यतरस्यां खन्य च इति एकं सूत्रमस्ति तत्र दत्तमस्ति पश्यतु प्रक्रिया युष्मदस्मदोर् अन्यतरस्यां खन्य च इति अण् प्रत्ययः भवति कस्मात् अण् प्रत्ययः भवति मम इत्यस्मात् अण् प्रत्ययः भवति किमस्ति मम अण् प्रत्ययः भवति तस्मात् पुनः तत्र किं भवति इति पश्यतु तत्र तवक ममकाव एकवचने इति एकं सूत्रमस्ति तेन सूत्रेण तत्र मम इत्यस्य स्थाने ममक इति आदेशः भवति ममक इति आदेशः भवति प्रकृतिस्थः ककारः किं भवति ममक इति भवति अण् प्रत्ययः भवति अण् प्रत्ययः अस्ति इति कृत्वा मामक इति तत्र अतिवृद्धिः भवति तत्र पुनः किं भवति तत्र मामक इति भवति तत्र अन्य सर्वप्रक्रियाः वयम् अग्रे पश्यामः पुनः तत्र आदिवृद्धिः भूत्वा तत्र पुनः टाप् प्रत्ययः भवति टाप् प्रत्ययः अपि भूत्वा तत्र मामका इति शब्दः भवति मामका इति शब्दः भवति तर्हि अत्र मामका इति टाप् प्रत्ययान्तः शब्दः मामका इति टाप् प्रत्ययान्तः शब्दः तत्र ककारः अस्ति अकारः अस्ति सर्वमस्ति परन्तु प्रत्ययस्थात् कात् पूर्वस्य इति सूत्रेण तत्र ककारात् पूर्वस्य अकारस्य इकारः न भवति किमर्थम् इत्युक्ते मामक इति प्रकृतिस्थः ककारः अस्ति न तु प्रत्ययस्थः ककारः
तेन कारणेन तत्र विशेषविधिः, तेन कारणेन वार्तिकम् आरब्धम्। तत्र किं भवति इति आचार्यः कथयति, मामकशब्दस्य ककारात् पूर्वस्य अकारस्य इकारादेशः भवति इति एतस्य वार्तिकस्य आशयः। तेन किं भवति, तत्र पश्यतु, तत्र मा म आ का इति अस्ति। तर्हि तत्र मकारोत्तरस्य ककारात् पूर्वस्य अकारस्य स्थाने इकारादेशः भवति मा म इ का इति भवति। तर्हि तत्र किं भवति, मिलित्वा मामिका इति रूपं भवति, मामिका इति रूपं भवति। एतस्य प्रक्रिया एतावदेव इदानीं जानन्तु। तत्र यद् बालमनोरमायामपि दत्तमस्ति, एतेषां सूत्राणां विवरणं तु अहम् इदानीं न करिष्यामि। यदा वयम् उत्तरकृदन्तप्रकरणं पश्यामः तदा तस्मिन् सन्दर्भे वयम् एतस्मिन् विषये अधिकविवरणं कुर्मः। केवलं तत्र एतावत्पर्यन्तं किञ्चित् पश्यतु, तावदेव वक्तव्यमस्ति। तत्र पुनः इदानीं वयम् अग्रे गच्छामः। तत्र अग्रिमः विषयः मामिका इति शब्दः निष्पन्नः। तदनन्तरम् इदानीं नरिका इति एकः शब्दः, नरिका इति शब्दः, नरान् कायति इति नरिका, नरान् कायति इति नरकशब्दः, तस्य स्त्रीलिङ्गे नरिका इति भवति। नरान् कायति, नरान् कायति इत्युक्ते किमस्ति, नरान् शब्दाययति, आह्वयति इति यावत्, नरकं प्रति सर्वदा आह्वयति। तेन कारणेन जनानां पुण्यकर्मणाम् अपेक्षया पापकर्मणि रुचिः अधिका भवति। कारणं ततः निमन्त्रणं सर्वदा भवति नरकात्। स्वर्गात् निमन्त्रणं न प्रेषयति, भवता स्वयं गन्तव्यमस्ति। अत्र निमन्त्रणं भवति यथेष्टं। नरान् कायति इति, नरान् कायति, नरान् शब्दाययति अथवा नरान् आह्वयति इति यावत् इति तस्य विग्रहवाक्यं। नरान् कायति इत्यस्य कै शब्दे इति धातुः अस्ति। कः धातुः? कै, कै धातु, कै शब्दे इति धातु। पश्यतु, कै इति धातुः अस्ति। कै शब्दे कायति, कायतः, कायन्ति, कायसि, कायतः, कायथ, कायामि, कायावः, कायामः इति सिद्धरूपमस्ति। तत्र शब्दे इत्यर्थे अस्ति तत्र कै इति धातु। तर्हि अत्र किमस्ति, कै इति धातु, तत्र कै इति धातोः तत्र किं भवति, नरान् कायति कै इति धातु, तत्र कै इति धातोः आतेजो उपदेशे अशिति इति सूत्रेण तत्र आत्वं भवति। आत्वं भवति चेत् का इति भवति, का इति भवति। तत्र आतोनुपसर्गे कः इति सूत्रेण कप् प्रत्ययः भवति। अनन्तरं तत्र आकारलोपः भवति, आतोलोप इति च इति तत्र किं भवति, आतोनुपसर्गे कः इति कप् प्रत्ययः, तत्र कप् प्रत्ययः किं भवति, तत्र आतोलोप इति च इति सूत्रेण आकारस्य लोपः भवति, तत्र क आ इति भवति। तर्हि कथं भवति, क इति भवति, क इति भवति। पुनः तत्र किं भवति, एतत् किं भवति, समासः भवति खलु। केन सह समासः भवति, नरान् इति अस्ति। नर, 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 शस, का, नर शस का इति भवति। नर, नर शस, नरान्, नरान् कायति इति अस्ति खलु। तर्हि द्वितीय बहुवचनं शस् प्रत्ययः, नरा, नर, तर्हि समासः भवति, उपपदसमासः, उपपदसमासः भवति। सुपो धातु प्रातिपदिकयोः इति सूत्रेण शस् प्रत्ययस्य लोपः भवति। तर्हि कः शब्दः भवति, नरक इति शब्दः। तर्हि अत्र भवन्तः पश्यन्तु, एवं प्रक्रिया भवति।
मूलतः कै इति धातु, कै इति धातु अस्ति। तत्र तत्र कै इति ऐकारस्य आदेशोपदेशे अशिति इति आत्वं भवति, तर्हि का इति भवति कप्रत्ययः। कप्रत्ययः भवन्तः जानन्ति आतोनुपसर्गे कः, कृदन्तप्रकरणं ये पठितवन्तः स्मरेयुः। आतोनुपसर्गे कः, ककारस्य अकारः, तत्र आतोलोप इति च इति सूत्रेण तत्र किं भवति, आकारस्य लोपः भवति, तर्हि क आ इति अन्ततो गत्वा किम् अवशिष्यते, क अवशिष्यते। कायति इति क, नरान् कायति इति नरक इति समासः। तर्हि तत्र एवमस्ति, नरक इति शब्दः अस्ति, नरकशब्दात् तत्र एवं भवति, टापु प्रत्ययः भवति। टापु प्रत्ययः भवति, टापु प्रत्ययः भवति इति कृत्वा तत्र किं भवति, अत्र वैशिष्ट्यं नाम, अत्र वसुतः नरक इति केवलं भवति चेत् प्रत्ययस्थककारः सर्वं तत्र अस्ति, प्रकृति अल प्रत्ययस्थः नास्ति, प्रकृतिस्थः अस्ति, रैट्। अनन्तरं तद् असुपः इत्यपि अस्ति खलु, तत्र सुप् अनन्तरमेव तत्र टाप् अस्ति। तेन सर्वकारणेन तत्र किं भवति, तत्र प्रत्ययस्तात् कात् पूर्वस्य इताप्यसुपः इति सूत्रेण तत्र किं न भवितुमर्हति, तत्र एतद् भवितुं नार्हति, ककारात् पूर्वस्य अकारस्य इकारः भवितुं नार्हति। तत्र विषयद्वयमस्ति, तत्र एकं तु तत्र किं प्रत्ययस्थः अस्ति, परन्तु तत्र एतद् अस्ति खलु, किं वदामः, किम् असुपः इति तत्र न भवति। तर्हि तेन कारणेन तत्र किं विशेषतया नियमः कृतः, विशेषवार्तिकं तत्र किं भवति, नरक इति शब्दः, नरका इति शब्दः भवति। तस्मात् तत्र किं भवति, रैट्, ककारः अपि विषयः अस्ति, ककारः अपि प्रत्ययस्थः नास्ति खलु, अत्र ककारः अपि धातु ककारः अस्ति खलु, प्रत्ययस्थः ककारः अपि अत्र न लभ्यते, प्रत्ययस्थः ककारः अपि न लभ्यते। तर्हि एवं विषयद्वयम् अस्ति, तत्र प्रत्ययस्थः ककारः अपि नास्ति, अनन्तरम् असुपः इत्यपि नास्ति। तर्हि एतद्द्वयं निमित्तं तत्र न भवति इति कृत्वा प्रत्ययस्थात् कात् पूर्वस्य इति सूत्रेण अत्र इकारः न भवति। तेन विशेषतः एतद् वार्तिकं किमस्ति, मामक नरकयोः उपसंख्यानम् इति वार्तिकेन अत्र ककारात् पूर्वस्य अकारस्य इकारादेशः। तर्हि नर इत्यस्य स्थाने किं भवति, न र आ का इति अस्ति खलु, तर्हि तत्र अकारस्य स्थाने इकारादेशः, तर्हि नरिका इति भवति, एवं भवति। तस्मात् सुप्रत्ययस्य लोपे नरिका इति शब्दः भवति। अग्रे गच्छामः वयम्। अग्रिमं वार्तिकं त्यक्त्यपोश्च इति वार्तिकमस्ति। त्यक्त्यपोश्च इति वार्तिकं, तत्र किमस्ति, तत्रापि एवमेव, किं प्रत्ययस्थात् कात् पूर्वस्य अत इत स्यात्, कस्य, त्यक् त्यपोश्च इति तत्र अस्ति। त्यगन्तशब्दः, त्यबन्तशब्दः, एभ्यः शब्देभ्यः प्रत्ययस्थककारात् पूर्वस्य अकारस्य इकारादेशः भवति इति तत्र वार्तिकस्य अर्थः। त्यगन्ते त्यबन्ते च प्रत्ययस्थात् कात् पूर्वस्य अकारस्य इत्वं वक्तव्यम्
इत्यर्थः। एतदग्रे वयम् एकं सूत्रं पठामः। उदीचा मातः स्थाने यकपूर्वायाः इति सूत्रमस्ति। उदीचा मातः त्यकपूर्वायाः क्षम्यतां यकपूर्वायाः इति एकं सूत्रमस्ति अग्रे। तस्य सूत्रस्य तत्र सूत्रे विकल्पविधिः अस्ति। तस्य विकल्पविधेः अपवादः सूत्रमहं विस्तरेण अग्रे वदिष्यामि। यदा यदा सूत्रम् आयाति तत्र अहम् एतस्य स्मारणमपि करिष्यामि। कारणम् इदानीं वयं तत्र गच्छामः चेत् पुनः अस्माकम् अत्र कनेक्षन् सम्यक् न भवति। भवन्तः इदानीं स्मरन्तु केवलम् उदीचा मातः स्थाने यकपूर्वायाः इति अग्रे सूत्रमस्ति एकं। तस्य सप्तमाध्यायस्य तृतीयपादे इदानीं भवतां ज्ञानाय किञ्चित् वदामि, स्मरणाय। वयं कानिचन सूत्राणि इदानीं सप्तमाध्यायस्यैव पठामः। वस्तुतः अस्माकं विषयः चलति कुत्र, कस्मिन् अध्याये प्रवर्तते? स्त्रीप्रत्यय प्रकरणं कुत्र अस्ति? चतुर्थाध्याये अस्ति खलु, चतुर्थाध्यायस्य प्रथमपादे। परन्तु इदानीम् अस्माकं चर्चा कुत्र चलति? इदानीम् अस्माकं चर्चा चलति सप्तमाध्यायस्य तृतीयपादे अस्माकं चर्चा चलति, रैट्? इतोपि कानिचन सूत्राणि स्त्रीप्रत्ययसम्बन्धीनि तत्र भवन्ति। तेन कारणेन तेषामपि सूत्राणाम् अत्र चर्चा भवति। तदनन्तरमेव वयं पुनः चतुर्थाध्यायं प्रति प्रत्यागच्छामः इति एकवारं स्मरन्तु। तत्र पश्यतु, दक्षिणस्यां दिशि इति तत्र अस्ति। दक्षिणस्यां दिशि अदूरे इत्यर्थे दक्षिणाशब्दात् दक्षिणादाच् इति सूत्रेण आच् प्रत्ययः भवति। एतत् सर्वं वयं पठितवन्तः, एतत् किमपि नवीनं नास्ति। पूर्वकृतन्तप्रकरणे वयम् एतत् पठितवन्तः इति मन्ये। तत्र किं भवति, तत्र किं पूर्णप्रक्रिया अहं न दर्शयामि, किञ्चित् यदि आवश्यकमस्ति अत्र तावत्पर्यन्तं वदामि। विग्रहवाक्यं किमस्ति? दक्षिणस्यां दिशि अदूरे इत्यर्थे दक्षिणाशब्दात् आच् प्रत्ययः। पूर्णप्रक्रियां न करोमि, यद् अनिवार्यमस्ति तावदेव करिष्यामि, अन्यथा बहु समयः भवति। तत्र एवं भवति। दक्षिणास्यां दिशि इति अस्ति। दक्षिणस्यां दिशि इति कृत्वा तत्र एतदपि करणीयं भवति। किं? ङि प्रत्ययः तत्र ङि भवति खलु। ङि प्रत्ययः भवति, तत्र एवं भवति। दक्षिण ङि आच् इति भवति। तत्र तद्धितान्तशब्दः अस्ति इति कृत्वा तत्र ङि तस्य लोपः भवति। सुबो धातु प्रातिपदिकयोः इति भसज्ञा भवति। यस्य इति च इति अकारलोपः भवति। तद्धितश्च असार्वविभक्तिः इति सूत्रेण तत्र किं भवति? अव्ययसंज्ञा भवति। अव्ययसंज्ञा भवति। तर्हि अव्ययसंज्ञा भवति चेत् तत्र भवा इत्यर्थे दक्षिणा पश्चात् पुरसस्त्यक् इति एकं सूत्रम्। किं सूत्रमस्ति? अत्र सर्वं दत्तमस्ति, बालमनोरमां पश्यन्तु। दक्षिणस्यां दिशि अदूरे इति विग्रहे दक्षिणादाच् इति आच् प्रत्ययः, तद्धितश्च असार्वविभक्तिः इति अव्ययत्वं, दक्षिणाशब्दात् भव इत्यर्थे, तत्र भव इत्यर्थे दक्षिणा पश्चात् पुरसस्त्यक् इति त्यक्। पूर्वकृतन्तप्रकरणं पश्यतु। किति च इति आदिवृद्धि, दाक्षिणात्यशब्दात् टाप् प्रत्ययः, एवं शब्दस्य निष्पत्तिः भवति। पश्यतु, दक्षिणाशब्दात् त्यक्, दक्षिणाशब्दात् त्यक् इति भवति। इदानीम् अस्माकं हस्ते इदानीं पश्यामः, आच् भवति, तत् सर्वम् अभवत्। इदानीं
दाक्षिणा इति शब्दः तस्मात् कः प्रत्ययः त्यक् प्रत्ययः इदानीं त्यक् इदानीं त्यक् प्रत्ययः राइट किति च ककारः इत् भवति ककारः इत् भवति चेत् तत्र किं भवति किति च इति सूत्रेण आदिवृद्धि भवति तर्हि दक्षिणा इत्यस्य स्थाने दाक्षिणा इति भवति दाक्षिणा प्लस किं भवति त्य इति दाक्षिणात्य शब्दः भवति दाक्षिणात्य शब्दः भवति राइट दाक्षिणात्य शब्दात् इदानीं किं भवति अग्रे दाक्षिणात्य शब्दात् टाप् तर्हि किं रूपं भवति दाक्षिणात्या इति भवति दाक्षिणात्या इति शब्दः भवति दाक्षिणात्या इति शब्दः भवति तर्हि एवं भवति तस्मात् इदानीं किं भवति स्वार्थे कप् प्रत्ययः भवति स्वार्थे कप् प्रत्ययः भवति कप् प्रत्ययः भवति चेत् तत्र एकः नियमः अस्ति केनः इति एकं सूत्रमस्ति केनः इति सूत्रेण तत्र टाप् प्रत्ययस्य आकारस्य ह्रस्वादेशः भवति ह्रस्वः भवति तर्हि किं भवति दा किमपि अहं नवीनं न वदामि सर्वं भवतां पुस्तके अस्ति भवन्तः केवलं बालमनोरमां पश्यन्तु अन्यथा कष्टं भवति ततः स्वार्थिकः कः केनः इति टापः ह्रस्वः पुनः टाप् इति तत्र भवति पश्यामः इदानीं किमस्ति अस्माभिः किं करणीयम् एकक्षणं दाक्षिणात्यक इति अभवत् आकारस्य ह्रस्वः दाक्षिणात्य इति भवति इति भवति पुनः एतस्मात् स्त्रीलिङ्गनिमित्तं पुनः टाप् प्रत्ययः तर्हि कः शब्दः भवति दा क्षि ना त्य इति भवति अहं किञ्चित् बुद्ध्या एव स्प्लिट् कृत्वा लिखितवान् भवताम् अवगमनाय अवगमनसरलतायै अहं किञ्चित् तत्र विभज्य लिखितवान् अस्मि एवम् अस्ति अस्माकं पुरतः शब्दः कथमस्ति दाक्षिणात्यका इति शब्दः तर्हि दाक्षिणात्यका इति शब्दात् इदानीं किं भवति त्यक् त्यक् प्रत्ययः त्यक् प्रत्ययस्य सूत्र वार्तिकस्य अर्थः कः अस्ति त्यक् प्रत्ययस्तात् पूर्वस्य अतः इत् स्यात् इति त्यक् त्यपोश्च त्यक् इत्यस्य अकारस्य अनन्तरं त्यप् इत्यस्य च अकारस्य किं भवति तत्र प्रत्ययस्तात् ककारात् पूर्वस्य त्यक् इत्यस्य अकारस्य त्यप् इत्यस्य अकारस्य च इकारादेशः भवति इति वार्तिकस्य अर्थः तेन किं भवति दाक्षिणा इति अस्ति य अनन्तरम् अकारस्य स्थाने इकारादेशः अनन्तरं का तर्हि कथं भवति कथं रूपं कथं प्रातिपदिकं भवति दाक्षिणा एवं भवति दाक्षिणाति का इति दाक्षिणात्यका इति भवति पुनः सुप्रत्यये तस्य लोपे तत्र किं भवति दाक्षिणात्यका
त्यका इति ऋतुं भवति। इति एतस्य निमित्तं तत्र एतद्वार्तिकं त्यक्तपोश्च इति त्यगन्तस्य उदाहरणं प्रतिपादितम्। तदनन्तरं तत्र त्यप् इत्यस्य उदाहरणमस्ति इहत्यका इति उदाहरणमस्ति। इहत्यका इति उदाहरणमस्ति। इहत्यका इत्यस्य कथं भवति? तत्र इहत्यः इत्युक्ते अस्मिन् देशे इत्यर्थे अस्मिन् इति इदं शब्दः, तत्र इदं शब्दः इत्यर्थे सप्तम्यन्त इदं शब्दात् तत्र किं भवति? इदमोहः इति एकं सूत्रमस्ति। इदमोहः इति सूत्रेण तत्र किं भवति? ह प्रत्ययः भवति। ह प्रत्ययः भवति। किं भवति? एकवारं दर्शयामि। एतस्य प्रक्रियां दर्शयितुमेव महान् समयः गच्छति। तत्र कथं भवति? अस्मिन् देशे इत्यर्थे कः शब्दः? सप्तम्यन्त इदं शब्दः। इदं शब्दः, इदं शब्दात् किं भवति? इदं शब्दात् कः प्रत्ययः भवति? ह इति प्रत्ययः भवति। तदनन्तरं किं भवति? तत्र इदमः इष् इति अस्ति। इदमः इष् इति इष् आदेशः भवति। इदम् इति शब्दस्य स्थाने इदमः इष्। इदमः इष् इति तत्र किं भवति? इष् भवति। षकारस्य लोपः भवति। तर्हि किं भवति? इह इति भवति। मिलित्वा किं कः शब्दः? इह इति शब्दः। राइट? तस्मात् तस्य अव्ययसंज्ञा भवति। तत्र किमस्ति? तद्धितश्च असार्वविभक्ति इति तत्र अव्ययसंज्ञा भवति। अव्ययसंज्ञा भवति। तस्मात् पुनः तस्मिन् विग्रहवाक्ये इह भवा इत्यर्थे इह भवा इत्यर्थे तत्र एकं सूत्रमस्ति अव्ययात् त्यप्। तदेव सूत्रमस्ति खलु? अव्ययात् त्यप्। सत्यम्, अव्ययात् त्यप् इति सूत्रमस्ति। अव्ययात् त्यप् इति एकं सूत्रं। तेन सूत्रेण तत्र कः प्रत्ययः भवति? त्यप् प्रत्ययः। त्यप् प्रत्यये पकारस्य लोपः भवति। तर्हि किं भवति? इह त्य इति भवति। तस्मात् स्त्रीत्वविवक्षायां टाप् प्रत्ययः। तर्हि इह त्या इति तत्र भवति। इहत्या इति भवति। इहत्या इति भवति चेत् तत्र किं भवति? त्यप् प्रत्ययः टाप्। तत्र तस्मात् पुनः स्वार्थे कप्रत्ययः। अन्य सर्वं पूर्वं यदा उक्तप्रकारेण पुनः केणः इति सूत्रेण तत्र किं भवति? ह्रस्वः भवति। तदनन्तरं का भवति? इहत्यक पुनः टाप्। तर्हि किं भवति? इ ह त्य आ का इति भवति। इहत्यका इति अस्ति। तत्र किं भवति? अनेन वार्तिकेन प्रत्ययस्तात् ककारात् पूर्वस्य अकारस्य इकारादेशः भवति। इकारादेशः भवति चेत् इ ह त्य इ का इति भवति। मिलित्वा इह
इहत्यका इति रूपं भवति। इहत्यका इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य पुनः हल्न्यादिलोपे इहत्यका इति रूपं भवति। इति दाक्षिणात्यका अनन्तरम् इहत्यका इति रूपद्वयं तत्र सिद्ध्यति। त्यक्तपोश्च इति वार्तिकं, त्यक्त्यपोश्च इति वार्तिकम्। एतेन तत्र एषः विषयः समाप्तः। तत्र वयम् अग्रिमं सूत्रं पश्यामः। न यासयोः इति, न यासयोः इति अस्ति। अत्र निषेधसूत्रमस्ति। न यासयोः, कस्य प्रतिषेधः क्रियते? न यासयोः इति प्रत्ययस्तात् कात् पूर्वस्य इदाप्यसुपः इति सूत्रेण विहितस्य इत्वस्य निषेधः क्रियते अस्मिन् सूत्रे। न यासयोः इति सप्तमाध्यायस्य तृतीयपादस्य सूत्रमस्ति। एतत् सूत्रार्थः यत्ततोः अस्य इत् न स्यात् इति अस्ति। न यासयोः इति सूत्रं पश्यतु। न इति अव्ययम्, यासयोः इति तत्र अस्ति। या अनन्तरं सा, तत्र एतयोः द्वयोः यत्तदोः इति वस्तुतः आशयः तस्य यत् तत् इत्येव विवक्षा अस्ति। यत् तत् तदेव यासयोः इति उक्तमस्ति, षष्ठीद्विवचनम् उक्तमस्ति, परन्तु यत् तत् इति तत्र विवक्षा अस्ति। या सा इति प्रथमान्तशब्दानां तत्र अनुकरणमस्ति। या इति शब्दः, सा इति शब्दः इति द्वयोः प्रथमान्तशब्दयोः तत्र अनुकरणमस्ति। तत्र यासयोः इत्यत्र या तथा सा तस्य अनुकरणमस्ति। तर्हि षष्ठन्तप्रयोगः कृतः। तत्र वस्तुतः टापन्तनिर्देशः इति नास्ति। टापन्तनिर्देशः नास्ति, यत्ततोः इत्येव अस्ति तत्र। तेन कारणेन सूत्रवृत्तौ यत्ततोः इति अस्ति। तत्र टापन्तविवक्षा नास्ति, यत्तत् इत्येव विवक्षा अस्ति। तेन कारणेन सूत्रार्थे तत्र किमस्ति? सूत्रार्थे यत्ततोः इति अस्ति। यत् तत्, यत्ततोः, यत् तत्। एतयोः द्वयोः शब्दयोः अकारस्य इकारादेशः न भवति इति सूत्रार्थः। कथमस्ति तत्र पश्यतु। यत्तदोः अस्य, अस्य इति अकारस्य इत् इकारादेशः न स्यात् इति सूत्रार्थः। पदच्छेदः करणीयः अत्र सम्यक्। यत्तदोः अकारस्य इकारः न स्यात् इति तत्र सूत्रार्थः। तत्र एतदेव अस्ति। या सा इत्येतयोः इकारादेशः न भवति इति तत्र उक्तमस्ति। या सा इत्यनयोः किं न भवति? तत्र सकारादेश ईकारादेशः न भवति इति अस्ति तत्र। तत्र एतावदस्ति। तत्र यका सका इति उदाहरणद्वयम् अहं पश्यामि। एतस्यापि किञ्चित् विवरणं कर्तव्यं भवति उदाहरणस्य। तेन कारणेन तत्र प्रथमं तु यत् तत् इति, तस्मात् तत्र यकच् यक इति पर्यन्तं करणीयं भवति। तेन कारणेन वयम् एवं कुर्मः। एतयोः द्वयोः उदाहरणयोः विवरणं वयं श्वः अस्माकं वर्गे कुर्मः। अद्य वयम् अहं पश्यामि, अद्य वयम् अत्र तिष्ठामः। एतयोः यका अनन्तरं सका इत्यनयोः विवरणेन सह वयं श्वः आरम्भं कुर्मः। अद्य एतावत् शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।